श्री हनुमति स्तोत्रम्। ओम हनुमते नमः। अंजनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करम् रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं लङ्कां दग्ध्वा महातेजा रामकार्यपरायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमं रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमं स्वान् वाप्नोति सर्वत्र विजयी भवेत्। अंजनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करम् रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं लङ्कां दग्ध्वा महातेजा रामकार्यपरायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमं रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमं स्वान् वाप्नोति सर्वत्र विजयी भवेत्। अंजनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करम् रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं लङ्कां दग्ध्वा महातेजा रामकार्यपरायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमं
रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमं स्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अंजनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करं रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं लङ्कां दग्ध्वा महातेजा रामकार्यपरायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमं रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमं स्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अंजनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करं रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं लङ्कां दग्ध्वा महातेजा रामकार्यपरायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमं रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमं स्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अंजनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करं रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं लङ्कां दग्ध्वा महातेजा रामकार्यपरायणः समुद्रं लङ्घयित्वा च
सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमम्। रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमम्। स्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अञ्जनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं। वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं। कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करम्। रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं। लङ्कां दग्ध्वा महातेजा रामकार्यपरायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमम्। रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमम्। स्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अञ्जनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं। वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं। कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करम्। रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं। लङ्कां दग्ध्वा महातेजा रामकार्यपरायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमम्। रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमम्। स्वान् कामान् वाप्नोति सर्वत्र विजयी भवेत्। अञ्जनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं। महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं। वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं। कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करम्। रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं।
लङ्कां दग्ध्वा महातेजा रामकार्ये परायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमम्। रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमम् स्वान् वाप्नोति सर्वत्र विजयी भवेत्। अञ्जनीगर्भसम्भूतं कपीन्द्रसचिवोत्तमं रामप्रियं महावीरं वन्दे वायुसुतं हरिं महाबलं महावीरं महाभीमं महाबलं महावीरं महोत्साहं महाबुद्धिं महाबलं रामदूतं महावीरं भक्तानां भयप्रदं वायुपुत्रं महासूरं वन्देऽहं मारुतात्मजं कञ्चनाद्रिसमाकारं कान्तिकुण्डलमण्डितम् अरुणाभं विशालाक्षं वन्दे लङ्काभयङ्करं रामाङ्गुलीयकं धृत्वा सीतायै प्रददो मुदा रामस्य दर्शनं कृत्वा सीताशोकविनाशनं लङ्कां दग्ध्वा महातेजा रामकार्ये परायणः समुद्रं लङ्घयित्वा च सीतां दृष्ट्वा पुनः प्रभुं रामाय कथयामास सीताया दुःखमुत्तमम्। रामस्य प्रियकारी च भक्तानां भयहारकः यः पठेत् प्रातरुत्थाय हनुमत्स्तोत्रमुत्तमं स्वान् वाप्नोति सर्वत्र विजयी भवेत्। श्रीहनुमत्स्तोत्रं सम्पूर्णम्।